नागकवचम्। नागराजस्य देवस्य कवचं सर्वकामदम्। ऋषिरस्य महादेवो गायत्री छन्द ईरितः। ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः। देवता नागराजस्तु फणामणिविराजितः। सर्वकामार्थ सिद्ध्यर्थे विनियोगः प्रकीर्तितः। अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तदा। कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं। वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः। उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं। मर्माङ्गमस्वनेनस्तु पादावस्वतरोऽवतु। वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः। तक्षको दक्षिणे पातु नैर्ऋत्यां शङ्खपालकः। महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः। उत्तरे कम्बलः पातु ईशान्यां नागभैरवः। ऊर्ध्वं चैरावतो धस्तात् नागभेतालनायकः। सदा सर्वत्र मां पातु नागलोकाधिनायकः। इति नागकवचं सम्पूर्णम्।